ఓం శ్రీమాత్రే నమః. శ్రీ బ్రహ్మాండ పురాణోత్తరఖండాంతర్గతం లలితోపాఖ్యానం చత్వారింశధ్యాయాత్మకం. ప్రథమోऽధ్యాయః. శ్రీమద్త్రిపురసుందర్యై లలితాంబాయై నమః. अखिलमहीमण्डलं पर्यटोऽगस्त्यस्य काञ्चीनगरे भगवता हयग्रीवेण समागमः. अगस्त्येन जगदुद्धारसाधनप्रश्ने हयग्रीवेण श्रीललिताम्बापरिचर्योपदेशः. शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये. अस्तु वः श्रेयसे नित्यं वस्तु वामाङ्गमैश्वरं यत्स्तृतीयो विदुषां तुरीयं तत्परं महः. अगस्त्यो नाम देवर्षि वेदाङ्गपारगः सर्वसिद्धान्तसारण्यो ब्रह्मानन्दोदयात्मकः. चचाराद्भुतहेतूनि तीर्थान्यायतनानि च शैलारण्यापगामुख्या सर्वान् जनपदानपि. तेषु तेष्वखिलान् जन्तून् ज्ञानतिमिरावृतान् शिष्णोदरपरान् दृष्ट्वा चिन्तयामास तान् प्रति. चिरं चिन्तयमानस्य चरतो वसुधामिमां प्राप्तमासीन् महापुण्यं काञ्चीनगरमद्भुतं. तत्र वारणशैलेन्द्रमेकाम्रनिलयं शिवं कामाक्षीं कलिदोषग्नीमपूजय तथात्मवान्. लोकहेतोरथार्द्रस्य चिन्तयानस्य धीमतः चिरकालेन तपसा तोषितो भूजनार्दनः. अयग्रीवां तनुं कृत्वा साक्षाच्चिन्मात्रविग्रहां शङ्खचक्राक्षवलयपुस्तकोज्ज्वलबाहुकां पूरयित्रीं जगत्कृत्स्नं प्रभया देहजातया. प्रादुर्बभूव पुरतो मुनेरमिततेजसः तं दृष्ट्वानन्दभरितः प्रणम्य च मुहुर्मुहुः. विनयावनतो भूत्वा स तुष्टाव जगत्पतिम्. अथोवाच जगन्नाथस्तुष्टोऽस्मि तपसा तव. वरं वरय भद्रं ते भविता भूसुरोत्तम. इति पृष्टो भगवता प्रोवाच द्विजसत्तमः. यदि तुष्टो असि भगवन्निमे पामरजान्तवः केनोपायेन मुक्तः सुरे तन्मे वक्तुर्महसि. इति पृष्टो द्विजेनाह देवदेवो जनार्दनः. एष एव पुरा प्रश्नः शिवेन कथितो मम. अयमेव कृतः प्रश्नो ब्रह्मणा च ततः परं कृतो दुर्वाससा पश्चात् भवता तु ततः परं. भवद्भिः सर्वलोकानां गुरुभूतेर्महात्मभिः ममोपदेशो लोकेशो प्रथितोऽस्तु वरान्मम. अहमादिर्हि भूतानामादिकर्ता स्वयं प्रभु सृष्टिस्थितिलयानां तु सर्वेषामपि कारकः. त्रिमूर्तिस्त्रिगुणातीतो गुणहीनो गुणाश्रयः. इच्छाविहारी भूतात्मा प्रधानपुरुषात्मकः. एवं भूतस्य मे ब्रह्मं स्त्रिजगद्रूपधारिणः. द्विधा कृतमभूद्रूपं प्रधानपुरुषात्मकं. मम प्रधानं यद्रूपं सर्वभूतगुणात्मकम्. अपरं यद्गुणातीतं परात् परतरं महत्. एकमैवैतयोर्ज्ञात्वा मुच्यते ते उभे किमु. तपोभिश्चिरकालोद्धैर्यमैश्च नियमैरपि त्यागैर्दुष्कर्मनाशान्ते मुक्तिराद्येन लभ्यते. यद्रूपं यद्गुणयुतं तद्गुणैक्येन लभ्यते. अन्यत् सर्वं जगद्रूपं कर्मभोगपरात्मकं. कर्मभिर्लभ्यते तच्च तत्त्यागेनापि लभ्यते. दुष्करस्तु तयोत्स्यागः सकलैरपि तापस. अनपायं च सुगमं सदसत्कर्मगोचरम्.
आत्मस्थेन गुणेनैव सता वाप्य सतापि वा आत्मैक्येनैव ज्ञानं सर्वसिद्धिप्रदायकं वर्णाश्रमविहीनानां पापिष्ठानां नृणामपि यद्रूपध्यानमात्रेण दुष्कृतं सुकृतायते ये अर्चयन्ति परां शक्तिं विधिना विधिनापि वा न ते संसारिणो नूनं मुक्ता एव न संशयः शिवोऽपि यां समाराध्य ध्यानयोगबलेन च ईश्वरः सर्वसिद्धीनामर्धनारीश्वरो अभवत् अन्ये अब्जमुखा देवा सिद्धास्तद्ध्यानवैभवात् तस्मादशेषलोकानां त्रिपुराराधनं विना नास्तो भोगापवर्गौ तु योगपद्येन कुत्रचित् तस्मान्मन्त्रास्त्रसंयुक्तन्यासपूर्वक्रमेण च तन्मनास्तद्गतप्राणस्तद्याजे तद्गतेह कः तदात्मैक्येन कर्माणि कुर्वन् मुक्तिमवाप्स्यति एतद्रहस्यमाख्यातं सर्वेषां हितकाम्यया सन्तुष्टेनैव भवतस्तपसा मुनिसत्तम देवाश्च ऋषयः सिद्धा मनुष्याश्च तथेतरे त्वन्मुखाम्भोजतो लब्ध्वा सिद्धिं यान्तु परात्पराम् इति तद्वचनं श्रुत्वा हयग्रीवस्य शार्ङ्गिणः प्रणिपत्य पुनर्वाक्यमुवाच मधुसूदनं भगवन् कीदृशं रूपं भवता यत्पुरोदितं किं विहारं किं प्रभावमेतन्मे वक्तुमर्हसि हयग्रीवः एषोंशभूतो देवर्षिर्हयग्रीवो ममापरः श्रोतुमिच्छसि यद्यत्त्वं ततस्तव वदत्ययम् इत्यादिश्य जगन्नाथो हयग्रीवं तपोनिधिं पुरतः कुम्भजातस्य मुनेरन्तरधीयत ततस्तु विस्मयाविष्टो हृष्टरोमा तपोधनः हयग्रीवेण मुनिनां स्वाश्रमं प्रत्यपद्यत। श्रीब्रह्माण्डपुराणे उत्तरखण्डे हयग्रीवागस्त्यसंवादे ललितोपाख्याने प्रथमोऽध्यायः।